न्दयवर्यने बलगय तेजोनादबिन्दुकलसरूपने बिन्दु कलसरूपे एळै्य निर्मलधातने ळै्य बेळगा आरुम यसिन्दुवे बत्तो धारकने एळेय वेण गाई इन्दुवे शरणागत वत्सलने येनैय बिलगाईतू क्रुपाद्रिष्टि प्रदायकने परमात्मने येनैय बिलगाईतू कामत्रोधगण दूरमाडुवने ैतततत्त्वरिष्टयने एलै वृणगायितु दक्षिणामूर्तिये भक्तिमुक्तिप्रदायकने एण्य वृणगायितु सर्व आधारसत्याय शनिदेवा तने स्वयं ज्योतिस्वरूपने एळैय्य बेळगायितु चिक्कल्मषायने सर्वसङ्कल्परहितने एळैय बेळगायितु संशय समर्थने ये निर्गुणने परिपोषित सर्वशोकनिवारणने ये नैय वैरायितु सर्वसाक्षि युनी सर्वचित्र विचित्र युनीने एळैया बेणगायितु साक्षात् शिवस्वरूपने नित्यशुद्धायने निर्विकल्पस्वरूपने एळैव बेळगायितु मस्वरूपने सर्वभूतनिवारणने एळैय्य बेडगायितु मननामगोचरणे परिपूर्णपरं ज्योतिये एळैय बिणगायितु योगीश्वराय प्रभाकररूपाय निरञ्जनाय रूपाय भक्तहृदयनिवासने एणैय्य बेणगायितु सदानन्दाय सर्वदुःखनिवारणाय शनिश्चराय एणैय्या बेणगायितु अपारमहिमा बान्धवाय मनोहराय एणै बिणगायितु वन्दे परमात्मा बन्धुभवरोगवैद्य प्रेमामृतपूर्णा एणै बेणगायितु प्रत्यक्षज्योतिरूपाय परमात्मास्वरूपणे चाणि देवाने येणय सर्वसंसारविवचेतन शनिमहादेव एलैय्य बेळगायितु निराकाररूपाय अखण्डत्रिगुणरूपाय आपद्बान्धवशनिदेव बेळगायितेलु यल्लिन प्रियने प्रेममूरुतिये ज्ञानमूरुतिये चिदानन्दमहिमने प्रणमस्वरूपने निर्गुणब्रह्मणे चैतन्यस्वरूपने बेळगायितु